शास्त्रा श्री गोदाच्यतुश्लोके नित्या भूषा निगमशिरसा निस्समोत्तुङ्गवार्ता कान्तो यस्या कचविलुलितै विरुलितैः कामुको माल्यरत्नै तूक्या यस्या श्रुतिसुभगया सुप्रभाता धरित्री सैषा देवी सकलजननी सिञ्चतां मामपाङ्गै माता चेत् तुलसी पिता यदि तव श्रीविष्णुचित्तो महान् भ्राता चेद्यतिशेखर प्रियतम श्रीरङ्गधामा यदि ज्ञातारस्थनया त्वदुक्तिसरसस्थन्येन संवर्धिता गोदा देवि कथं त्वमन्य साधारणा श्रीरसी कल्पादौ हरिणा स्वयं जनहितं दृष्टेन सर्वात्मना प्रोक्तं स्वस्य च कीर्तनं प्रपदनं स्वस्मैव सूनात्मनम् सर्वेषां प्रकटं विधातुमनिशं श्रीधन्विनव्ये पुरे जातां वैदिकविष्णुचित्ततनयां गोदामुदारां स्तुमः आकूतस्य परिष्क्रियामनुपमामासेचनं चक्षुषो आनन्दस्य परम्परामनुगुणो रामशैलेशितुः तद्धोर्मध्यकिरीटकोटिघटित शोचिष्टकस्तूरिका माल्या मोद सयेधितात्मविभवां गोदामुदारां स्तुमः मङ्गलाष्टकानि शोचिष्टमालिका बन्ध गन्धबन्धुरजिष्णवे विष्णुचित्ततनुजायै गोदायै नित्यमङ्गलम् मादृशा किञ्चनत्राण बद्धकङ्कणपालये विष्णुचित्ततनुजायै गोदायै नित्यमङ्गलम् श्रीमाते विष्णुचित्तार्य நந்தநந்தன நித்யமங்களம் மனோனந்தனக நந்தனசந்தை நித்தமம் கர்க்கே பூர்வல் கோதாம் வந்தே ஸ்ரீரங்கநாயகி வந்தே ஸ்ரீரங்கநாயகி